विश्वनाथाय नमः स्थापयामि, त्र्यंबकाय नमः स्थापयामि, केदारनाथाय नमः स्थापयामि, घुष्मेश्वराय नमः अहं स्थापयामि। प्रतिष्ठा सर्वदेवानां मित्राणां प्रतिष्ठा करो यत्र मंडल देवतेषु प्रतिष्ठा वरदा भवः। आत्मफूल राखवाना। ओम सौराष्ट्रे सोमनाथम श्रीशैले मल्लिकार्जुनम उज्जैन्यं महाकालम ओंकारम अमलेश्वरम परल्यं वैजनाथम डाकिन्या भीमशंकरम सेतु वंदे रामेशम नागेशम दारुकावने वारणिषा विश्वेश्वरम त्र्यंबकम गोमती तटे हिमालय तु केदारम घुष्मेश्वरम शिवालय एतानि ज्योतिर्लिंगानि सायं प्रातः पठे नर सप्त जन्मकृत पापम स्मरणेन विनश्यते। द्वादश ज्योतिर्लिंगाय नमः। सकलोपचारार्थे गंधाक्षर पुष्पम समर्पयामि। फरी ડાબામાં ચોખા રાખવાના। આ 9 નાગ છે ત્યાં વધાવવાના છે। ઓમ અનંતાય નમઃ અહં સ્થાપયામિ, શેષાય નમઃ અહં સ્થાપયામિ, વાસુકીય નમઃ અહં સ્થાપયામિ, તક્ષકાય નમઃ અહં સ્થાપયામિ, કર્કોટકાય નમઃ અહં સ્થાપયામિ, શંખપાલાય નમઃ અહં સ્થાપયામિ, નીલાય નમઃ અહં સ્થાપયામિ, કમલાય નમઃ અહં સ્થાપયામિ, મહાપદ્માય નમઃ અહં સ્થાપયામિ। બધા ચોખા બધાઈ દો। પ્રતિષ્ઠા સર્વદેવાના મિત્રા પ્રતિષ્ઠા કરો યત્ર મંડળ દેવતે સુપ્રતિષ્ઠા વરદા ભવ। પુષ્પની પાંખડી હાથમાં રાખવાની। ओम नवकुल नागाय विद्महे विषदंताय धीमहि तन्न सर्प प्रचोदयात्। आवनार्थे आसनार्थे पुष्पम समर्पयामि। હવે જે છે ને એ શિવલિંગ વચ્ચે મૂકવાનું તાસની અંદર અને ફરતા ફરતા એ નાગ ઉઠવી દો। તરભાણા બે બાય પાન રાખવું ને पान शिवलिंग पान बार कई बार तो बड़ा बे बार ने फरता फरता ये नाग ने उठी दो। ધુમાડો થશે પંખો કરશું તો વાંધો નહીં। હવે હજી તો વાર લાગશે આપણે ઓવનની। સ્નાનદે શુદ્ધાચમનિયમ સમર્પયામિ। एवं पूर्व पूजन समाप्य। शिवलिंग पर बिलीपत्र चढ़े आपो। बिल्वपत्रम समर्पयामि। जो एकदम धीरे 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 टीपू जल पड़वा देवानुं छे, अभिषेक करवानो छे। बराबर। ओम श्री पुष्पंत उवाच महिम्न पारं ते परम विदुषो यजसदसि सुतेर्ब्रह्मादीनामपि ददवसन्ना त्वयि गिर अथा वाच्य सर्व स्वमति परिणामावधिगुणन् ममाप्यस्तोत्रे हरनिरभवाद परिकरो अतीत पंथानं तव च महिमा वामनसयो वृतद्यावृत्यायं चकितं विदत्ते श्रुतिरपि सकस्य स्तोतव्य कदिविदगुणकस्य विषयं वदेत्तर्वाचीने पतति न मन कस्य न वच मधुस्फीता वाच परममृदनेमितवत तव ब्रह्मन् किवा गपिसुरगुरो विस्मयपदं मम त्वेतं वाणी गुणकथन पुण्येन भवत मुनामित्यर्थेऽस्मिन् पुरवतन बुद्धे व्यवसितं तवेश्वर्यं यत् जगदुदय रक्षाय प्रलयकृत् त्रयीवस्तु व्यस्तं त्रिषु सुगुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणियामरमणि विहन्तो व्याक्रोशि विदतैके जडधिय किमिह किङ्काय सकलु किमवाय त्रिभुवनं किमाधारो धाता सृजति किमपादानयिति च अतः कैयैश्वर्यै त्वयनवसरदुस्तो हतधिय कुतर्कोऽयं काञ्चिन्मुखरयति मोहाय जगत अजन्मानो लोकं किमवयववन्तोऽपि जगता मदिष्टातारं किं
भवविधिर्नादत्य भवति अनिशो वा कुर्यात् भुवनजनैक परिकरो यतो मन्दास्त्वा प्रथमवरसंसेरतैमे त्रैसाङ्ख्ययोगं पशुपतिमतं वैष्णवमिति प्रवीण्यै प्रस्थाने परमिदमदपाथ्यमिति च रुचिना वैचित्रा यदजुकुटिलनानापतजुषा नृणामेको गम्य त्वमसि पयसामणवैव महोक्षकट्वाङ्गं परशुरजिनं भस्मफणिनं कपालं चैतीय तव वरदतन्त्रोपकरणम् सुरासाताम्रोद्धे ददति तु भवाद्भूप्रणिहितं न हि स्वात्मा रामं विषयमगतृष्णा भ्रमयति ध्रुवं कच्चित् सर्वं सकलं परस्त्वध्रुवमिदं परो द्रव्याद्रव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनते विस्मितैव तुवञ्जे हेमित्वा न खलु ननु दुष्टा मुखरता तवैश्वर्यं यत्नादो परिविरक्षो हरिरदं परिच्छेतु याता वनलमलल स्कन्दवपुष ततो भक्ति श्रद्धा वर गुरु गुणद्भ्यारे हराय उच्यति नमो नमः जनसुखकुते सत्वदिक्तो मुडाय नमो नमः प्रमसिपदे निस्त्रिगुणे शिवाय नमो नमः पुरुषपरणीत चेत क्लेशवस्य क्वचेदं कवच तव गुणस्य मौलङ्घेने शश्वदद्धि इति चकितं मल्लीकृत्यं भक्तिरादात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितकिरीटसंस्यात् कज्जलं सिन्धुपात्रे सुरतर्वरशाखा लेखने पत्रे भूर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीशपारं न याति असुरसुरमुनीन्द्रे रचितेन्द्रमौले ग्रन्थितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगणवरिष्ठपुष्पदन्ताभिधानो रुचिरमलभुवत्ते स्तोत्रमेतच्चकार हर हर नवर्दं दुर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तपुमान्यं स भवति शिवलोके रुद्रस्तुल्यस्ततात तच्युतरधनायु पुत्र वा कीर्तिमान् च महेशानापरो देवो महिम्नो नापरास्तुति अघोरानापरो मन्त्रो नास्ति तत्त्वो गुरो परं दीक्षाः दानं तपस्थित ज्ञानं यागादिका क्रिया महिम्नस्तो पाठस्य कलानान्तिं षोडशीं कुसुमदशन नाम सर्वगन्धर्वराज शशिधरवर मूले देवदेवस्य दास सकलु निजमहिम्नो भ्रष्ट एवास्य रोषात् तव नमिदमकार्षि दिव्य दिव्य महिम्नं सुरवरमुनि पूज्यं स्वर्गमोक्षकेतु पठति यदि मनुष्य प्राञ्जलि नान्यचेता व्रजति शिवसमीपं किन्नरैस्तु विमानं तव नमिदमोघं पुष्पदन्तं प्रणीतम् श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रणीतो भवति भूतपतेर्महेश इत्येषा वाङ्मयी पूजा श्रीमत्शङ्करपादयो अर्पिता तेन देवेश प्रियन्ता मे सदा शिवम् एककालं द्विकालं वा त्रिकालं य पठे नर सर्वपापविनिर्मुक्ति शिवलोके महीयते यदक्षरं पदभ्रष्टं मात्राहीनं यद्भवेत् तत्सर्वं संयतादेव प्रसीद परमेश्वरः ॐ पूर्णमिदं पूर्णात् पूर्णमुदच्यते पुण्यं पुण्यमेवावशिष्यते ॐ શાંતિ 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 ઓમ નમઃ શિવાય બોલતું જવાનું અને બધું જે છે ને અભિષેક ચડાવી દેવાનું મનમાં બોલતું જવાનું.